श्रीमद्वाल्मीकिरामायणं युद्धकाण्डं त्रयोविंशत्यधिकशततमः सर्गः अनुज्ञातं तु रामेण हंसयुक्तं महानादम् उत्पपातविहायसं पातयित्वा ततश्चक्षुः सर्वतो रघुनन्दन अब्रवीन् मैथिलीं सीतां रामशिशिनिभाननाम् कैलासशिखराकरे त्रिकूट शिखरे स्थिता लगा मी क्षस्वैदे निर्मता एक पश्य पश्यंस कर्दम हरीना राक्षसा चीते विशस नम मह दत्व तव ही तो, तव हेतुलाक्षी तो निहते रावण कुंभकर्णोत्र निहत प्रहृ प्रहृत निषाचर धूम्राक्षा निहत वानरे हनुमता विद्युन्मािहत सुषेणेन महात्मना महात्म नेन्द्रजित छात्र रावनिर्निहतो प्रणे अङ्गने अङ्गदे निहतो, निहतो विकटो नाम राक्षसः विरूपाक्षश्च दुष्प्रेक्षो महाप महत् महापार्श्वमहोदरौ

प्रांतकौ युद्धो मत्तः मत्तः राक्षसप्रबराम् उभौ निकुंब निकुंबशैवकुंबश कुंभकर्णात्मजौ बलि वज्रदं श्रस्यदं श्रस्य बहुवौ राक्षसाहता मकर राक्षस्य दुर्दर्शो मया युधिनिपातिता अकंपनस्य निहत शोणिताक्षस्य वीरयमान ूपाक्षश्च प्रजङ्गश्च प्रजङ्गश्च निहतौ तु माहवे विद्युज्जिह्वोऽत्र निहतो राक्षसो भीमदर्शनः यज्ञशत्रुश्च निहतः सुप्र uh, सुप्त सुप्तघ्नश्च महाबलः सूर्यशत्रुश्च निहतो ब्रह्मशत्रुस्ततापर अत्र मन्दोदरी नाम भार्या तम् पर्य देव यत् पत्नीनां सहस्रेण सागरेण परिवारिता एतत्तु दृश्यते तीर्थं समुद्रस्य वरानने यत्र सागरमुत्तीर्य तां रात्रिमुषिता वयम् एष सेतुर्मया बद्द सागरे लवनार्नवे तव हेतु नलसेतु नलसे सु दुष्क पश्य सागरम्षोभ्यम वैदे वरुणा अपरा मव शुक्तिसमाकुलं हिरण्यनाभं शैलेन्द्रं काञ्चनं पश्य मैथिली विश्रमार्थं हनुमतो भिद्वा सागरमुत्थितम् एतत् कृक्षौ समुद्रस्य स्कन्द uh, स्कन्धावारनिवेशनम् अत्र पूर्वं मा देव प्रसादमकरो एतत्तु दृश्यते तीर्थं सागरस्य महात्मना सेतु बंध इति क्यातम त्रयलोके नच पूजितम् एतद् पवित्रम् परम् महापातकनाशनम् अत्र राक्षसराजोयम् आजगाम विभिषणं एशास दृश्यते सीते किष्किंदा चित्रकानना सुग्रीवस्य पुरीत्रम्या यत्र वाली मयाता अतद् सीता किष्किंदम् वाली पालितम् अब्रवीत् प्रश्रितं वाक्यं रामं प्रणयसाध्व प्रणयसाध्वसा सुग्रीव प्रियमार्य प्रियमार्याभिस्तारा प्रमुखतो नृप अन्येषां वानरेन्द्राणां स्त्रीभिः परिवृता ह्यहं गन्तुमिच्छे सहायो राजधानीं त्वया सह एवमुक्तो तवैदेह्या देह्या राघवः प्रत्युवाच

उद्वीक्ष्य सोब्रवी प्रिये स नारीणां वानराणां महात्मनां राघवेणाभ्यनुज्ञाता मैथिलीप्रियकाम्यया त्वर त्वमभिगच्छामो गृह्य वानरप्योषितः अयोध्यां दर्शयिष्यामः सर्वा दशरथस्त्रियां सुग्रीवस्य वच श्रुत्वा तारा सर्वाङ्गशोभना आहूय चाब्रवीत् सर्व वानराणां तु योषिता सुग्रीवेणाभ्यनुज्ञाता गन्तुं सर्वैश्च वानरैः मम चापि प्रियं कार्यम् दर्शनेन च प्रवेशं चैव रामस्य प्रौरजनपतेहिः विभूतिं चैव सर्वासाम् श्रीनां दशरथस्य च तारयाचाप्यनुज्ञाता सर्ववानरयोषित निपत्य नि, निपत्य वि विधिपूर्वं तु कृत्वा चापि प्रदक्षिणं अद्यारोहन् विमानं तन् तत् सीता दर्शनकाङ्क्षया ताभिः सहोत्थितं शीघ्रं विमानं प्रेक्ष्य राघवः दृश्यमुखसमीपे तु वैदेहीं पुनरब्रवीत् दृश्यते सौ महान् सीते सविद् सविद्युदिव तो यदर्ष्यमुको गिरिवर कांचनैर दातु दातु बिर्वृत अत्राहं वानरेन्द्रेण सुग्रीवेण समागत समयश्चक्रतः सीते वदातं वालिनो मया एषा दृश्यते पंपा नलिनी चित्रकानना त्वया निहिनो विहिनो त्वया विहीनो यत्राहं विललापसु दुःखिता अस्यास्ति रे मया दृष्टा शबरी धर्मचारिणी अत्रयो यो जनम बाहुश्च कबन्धो निहतो मया दृश्यते सौजनस्थाने श्रीमान् सीते वनस्पतिः जटायुश्च महातेजस्तव हेतो विलासिनी रावणेन हतो यत्र पक्षिणां प्रवरो

वार वार वर वरवर्णित वरवर्णिनी कर्णशाल तत चित्र दृश्यते शुभ दर्शने यत्रत्वम राक्षसेन्द्रेण रावणेन हृता बला एषा गोदवरी रम्या प्रसन्न सलील शुभ अगस्तस्य आश्रमस्य शैव दृश्यते कदलीवृतः दीप्तच्छै दीप्तश्चैवाश्रमो हेष सुतीक्ष्णस्य महात्मनः दृश्यते चैव वैदेही शरबङ्ग आश्रमो महान उपायत सहस्राक्षो यत्र चक्रपुरन्दरः येतेते तामसा देवी दृश्यन्ते तनु मध्ये तनु मध्येमे અગ્નિકુલપતિ સૂર્યવૈશ્વા અસ્મિંદિરાધો નિયતો મત સીતે તાપસી ધર્મચારિણી અસૌ સુત સુતનુ શૈલેન્દ્ર ચિકૂટ પ્રકાશતે ैकयी पुत्र प्रसादयितुमागतः एषा सा यमुना तम्या दृश्यते चित्रकानना भरद्वाजाश्रम श्रीमान् दृश्यते चैष मैथिली इयं च दृश्यते गङ्गा पुण्या त्रिपदगा नदी नाना द्विजगणकीर्णा संप्रितकानम् शृङ्गवेरपुरं चैतद् गुहोऽत्र सखा मम एषा सा दृश्यते सीते सरयूर्युपमालिनी नानातरु तरु नाना, नाना सम्प्रपुष्पितकानना एषा सा दृश्यते सीते राजधानी पितुर्मम अयोध्यां कुरु वै देही प्रणामं पुनरागता ततस्ते वानरास्सर्वे राक्षसाः सविभीषणाः उत्पत्योत्पत्य संघृष्टास्तां पुरीं ददृशस्तदा ततस्तु तां पाण्डुरः हर्म्यमालिनीं विशाललक्ष्यां विशालकक्ष्यां गजवाजिभिर्वृतां पुरीम् अपश्यन् प्लवगाः स राक्षसाः पुरी यतामरां यतामरावतीम् इत्याशे श्रीमद् रामायणे वाल्मीकिये आदि काव्ये युद्धकांडे त्रयोविंशत्यधिकशततमः सर्गः